मृतसञ्जीवनस्तोत्रम् एवमाराध्यगौरीशम् देवम् मृत्युञ्जयेश्वरम् मृतसञ्जीवनम् नाम्न्या कवचम् प्रजपेत् सदा सारात्सारतरम् पुण्यम् गुह्याद्गुह्यतरम् शुभम् महादेवस्य कवचम् मृतसञ्जीवनामकम् समाहितमना भूत्वा शृणुष्व कवचं शुभं दिव्यकवचं। रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेव प्राच्यां मां पातु सर्वदा दधानः शक्तिमभयाम् त्रिमुखं षड्भुजः प्रभो सदाशिवोऽग्निरूपी मामाग्नेयां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभो यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो माम् नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे माम् सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्याम् मारुतात्माम् शङ्करः पातु सर्वदा शङ्खाभयकरस्थो माम् नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभो शूलाभयकरः सर्वविद्या नामाधिनायकः ईशानात्मा तथैशान्यम् पातु माम् परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मादः सदावतु शिरोमे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोकेशस्त्रीनेत्रो लोचनेऽवतु भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेवा वोष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकिमत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रः स्तनौ पातु उदरम जगदीश्वर नाभं पाँ विक्ष पाशो मे पावतीपति कटद्वय गिरीशो मे पृष्ठ मे प्रमता गुह्यं पातु पा मेरो पा भैरव मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरिशः पातु मे भार्यां भवः पातु मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचम् पुण्यं देवतानां दुर्लभम् मृतसंजीवनं नाम्न्या महादेवेन कीर्तितम् सहस्रावर्तनं चास्य पुरश्चरणमीलितम् यः पटेच्छुणुयान्नित्यम् श्रावयेत्सु समाहितः सकालं मृत्युं निर्जित्य सदायुष्यम् समश्नुते हस्तेन वा यदा सृष्ट्वा सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमसौ जयति सर्वदा अणिमादिगुणैश्वर्यम् लभते मानवोत्तमः युद्धारम्भे पटे त्वेदमष्टाविंशतिवारकम् युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चस्त्राणि क्षयम् कुर्वन्ति तस्य वै विजयं लभते देवयुद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततम् यः पठेत् कवचम् शुभम् अक्षयम् लभते सौख्यमिह लोके परत्र च सर्वव्याधिर्विनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतम् मृतसञ्जीवनम् नाम्न्या देवतैरपि दुर्लभम् इति वसिष्ठकृतमृतसञ्जीवनकवचस्तोत्रम्